अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी त्रिदिनात्मिकीं यात्राम् उद्दिश्य संयुक्त राज्य अमेरिका देशं प्रति प्रस्थितः। प्रधानमन्त्री मोदी क्वाड नेतॄणां चतुर्थे शिखर सम्मेलने सहभागितां समाचरेत्। सममेव असौ अनेकैः नेतृभिः समं द्विपक्षीयाः मन्त्रणाः अपि कुर्यात्। प्रधानमंत्री नरेन्द्र मोदी संयुक्त राष्ट्र महासभायां भविष्य के शिखर इत्येतत् सम्मेलनं सम्बोधयेत्। तत्र भारतीयं समुदायमपि मिलेत् प्रधानमंत्री। संयुक्त राज्य अमेरिकायाः समवाय प्रमुखैः समं संवादमपि करिष्यति प्रधानमंत्री मोदी। जम्मू कश्मीर हरियाणा राज्ययोः निर्वाचन प्रचारः सजवं प्रवर्तमानः। अमित शाह जम्मू संभागस्य 5 विधानसभा क्षेत्रेषु कुर्यात् निर्वाचन प्रचारम्। तावत् कांग्रेस दलस्य नेता मल्लिकार्जुन खड़गे इत्येषः अपि कुर्यात् जम्मू कश्मीरे जनसभाम्। आम आदमी पार्टी इति दलस्य नेत्री आतिशी इत्येषा अद्य दिल्ल्याः मुख्यमन्त्रित्वेन शपथं गृह्णीयात्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः आतिशी इत्येतस्याः अथ 5 अन्येषां मन्त्रिणां नियुक्त्यर्थमपि स्वीकृतिं प्रदत्तवती। विदेशवार्तायां श्रीलङ्कादेशे अद्य राष्ट्रपतिपदनिर्वाचनाय मतदानानि। निवर्तमान राष्ट्रपतिं रानिल विक्रमसिंघे इत्यमुं समेत्य 38 प्रत्याशिनः निर्वाचनं स्पर्धन्ते। तत्र 70 लक्षाधिकैककोटि मतदातारः नैजं मताधिकारं प्रयोक्ष्यन्ति। क्रीडावार्तायां चेन्नई निकष स्पर्धायां भारतस्य बांग्लादेशं विरुध्य सुदृढा स्थितिः। भारतीयं दलं साम्प्रतं यावत् 8,100 धावनाङ्कैः अग्रत्वमस्ति भजमानं। तावत् स्पर्धायाः द्वितीयक्रमे भारतेन क्रीडकत्रयस्य हानिपुरस्सरम् अर्जिताः 81 धावनाङ्काः। वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी त्रिदिनात्मिकीं यात्राम् उद्दिश्य संयुक्त राज्य अमेरिका देशं प्रति प्रस्थितः। तत्र हि सर्वादौ प्रधानमन्त्री मोदी अद्य विल्मिङ्ग्टन् इत्यत्र आयोज्यमाने क्वाड नेतॄणां सम्मेलने सहभागितां कुर्यात्। सम्मेलनात् पृथक् प्रधानमन्त्री मोदी अनेकैः नेतृभिः समं द्विपक्षीयां मन्त्रणां करिष्यति। भवद्भिः ज्ञेयं यत् भारतम् आगामि वर्षे क्वाड सम्मेलनस्य अध्यक्षतां समाचरिष्यति। निजयात्रावधौ प्रधानमन्त्री नरेन्द्र मोदी श्वः अर्थात् रविवासरे प्रवासि भारतीयैः समं संवादं साधयिष्यति। सोमवासरे तावत् असौ न्यूयॉर्क नगरे संयुक्त राष्ट्र महासभायां भविष्य के शिखर इत्येतत् सम्मेलनं सम्बोधयिष्यति। सम्मेलनस्य विषयः अस्ति सुष्ठु भविष्यार्थं बहुपक्षीयं समाधानम् इति। महासभायां भारतं वैश्विक विकास सम्बद्धानाम् आवश्यकतानाम् आकाङ्क्षाणां च विषये प्रकाशयिष्यति अथ समवेशि निष्पक्ष सतत विकास प्रकरणेषु स्वीयं पक्षम् उपस्थापयिष्यति। विदेश मन्त्रालयस्य अनुसारं प्रधानमन्त्री नरेन्द्र मोदी अत्याधुनिक क्षेत्रेषु सहयोग समेधनम् उद्दिश्य संयुक्त राज्य अमेरिकायाः समवायानां प्रमुखान् अपि मेलिष्यति। प्रधानमन्त्री नरेन्द्र मोदी त्रिदिवसीय यात्रायै संयुक्त राज्य अमेरिका देशस्य यात्रायै प्रस्थितः आसीत्। सामाजिक अन्तर्जालपटले एक्स इत्यत्र प्रधानमन्त्री कार्यालय पक्षतः लिखितं गतं यत् प्रधानमन्त्री नरेन्द्र मोदी संयुक्त राज्य अमेरिका देशाय प्रस्थितः, यत्र सः क्वाड शिखर सम्मेलने एकस्मिन् सामुदायिक कार्यक्रमे भविष्यस्य शिखर सम्मेलने अथ अन्य द्विपक्षीयोपवेशनानि सम्बोधनेन सह विभिन्न कार्यक्रमेषु भागं ग्रहीष्यति। महाराष्ट्र यात्रायां प्रधानमन्त्री वर्धा इत्यत्र गतदिने राष्ट्रिय कार्यक्रमे भागं गृहीतवान्। सः विविध शिल्पिभिः सह मिलितवान्। अनेके शिल्पिनः प्रदर्शनीस्थले स्वकौशलस्य योजनायाः च विषये सूचितवन्तः। अवधेयं यत् विश्वकर्मा योजनायाः कार्यान्वयनस्य 1 वर्षं पूर्णम् अभवत्। योजनायाः अन्तर्गतं देशस्य
पारम्परिकशिल्पीनाम् 18 विभिन्नवर्गाणाम् अभिज्ञाय तेभ्यः 3 लक्षरूप्यकाणि यावत् ऋणसुविधा प्रदत्ता भवति। तेषां कौशलवर्धनाय प्रशिक्षणस्य व्यवस्था अपि कृता अस्ति। प्रधानमंत्री विश्वकर्मा योजना वंचितेभ्यः सुविधां प्रदातुं तेभ्यः वृत्त्यवसरान् स्रष्टुं च केन्द्रप्रशासनस्य प्रमुखः प्रयासः अस्ति। प्रधानमंत्री महाराष्ट्र प्रशासनस्य आचार्य चाणक्य कौशल विकास केन्द्रम् उद्घाटितवान्, यस्मिन् 15तः 45 वयोवर्षाणां यूनां प्रशिक्षणं भविष्यति। सहैव राज्यस्य 1000 महाविद्यालयेषु कौशल विकास प्रशिक्षण केन्द्राणि स्थापितानि भविष्यन्ति। पुण्यश्लोक अहिल्यादेवी होल्कर महिला नवाचार योजना अपि प्रधानमंत्री आरब्धवान्। प्रधानमन्त्रिणा तत्र उक्तं यत् क्वाड दलं कृषक विरोधी दलम् अस्ति। विदर्भ के कपास से यही हाई क्वालिटी फैब्रिक बनेगा और यहीं पर फैब्रिक से फैशन के मुताबिक कपड़े तैयार किए जाएंगे। ये फैशन विदेशों तक एक्सपोर्ट होगा। इससे किसानों को खेती में होने वाला नुकसान बंद होगा, उन्हें उनकी फसल की अच्छी कीमत मिलेगी, उसमें वैल्यू एडिशन होगा। अकेले पीएम मित्र पार्क से ही यहां 8 से 10 हजार करोड़ रुपए के निवेश की संभावना है। इससे विदर्भ और महाराष्ट्र में युवाओं के लिए रोजगार के 1 लाख से ज्यादा नए अवसर बनेंगे। असमराज्ये पीएम विश्वकर्मा इति योजनायाः वर्षपूर्तिम् उपलक्ष्य गुवाहाटीनगरे स्थिते प्रधानमंत्री कौशल केन्द्रे एकदिवसीयः कार्यक्रमः आयोजितः गतः। कार्यक्रमे गुवाहाटी लोकसभा सांसदा बिजुली कलिता मेधी अथ कौशल विकास विभागस्य अधिकारिणः उपस्थिताः आसन्। समारोहे आहत्य 23 प्रशिक्षित लाभार्थिभ्यः पीएम विश्वकर्मा इति योजनायाः प्रमाणपत्राणि प्रदत्तं गतानि। Also, we have trained around 40,000 Vishwakarmas. We are very happy that the government has given them the opportunity to build up their life and to take this profession. Whatever they have took the training, they can take it as a profession, and they will get enough loan from the banks, and they can make proud. And they can also give employment to a lot of people. राष्ट्रपतिपदासीना द्रौपदी मुर्मुः झारखण्डस्य 2 दिवसीय यात्रायाम् अस्ति। राष्ट्रपतिना रांचीनगरे ICAR राष्ट्रिय कृष्युच्चतर प्रसंस्करण संस्थानस्य शताब्दी समारोहे दीप प्रज्वलनेन कार्यक्रमस्य आरम्भं विहितम्। एतस्मिन् कार्यक्रमे राज्यपालः संतोषकुमार गंगवारः, केन्द्रीय कृषिमन्त्री शिवराज सिंह चौहानः, झारखण्ड राज्यस्य मुख्यमन्त्री हेमंत सोरेन इत्यसौ अपि उपस्थितः आसीत्। राष्ट्रपतिवर्यया तत्र उक्तं यत् कृषिपरिष्कारार्थं प्रशासनं ग्रामेषु उद्योगविस्तारः क्रियमाणः अस्ति। प्रशासनेन प्राकृतिककृषिसम्बद्धानाम् उत्पादानाम् आपूर्तिशृङ्खलां सुदृढीक्रियते। प्रधानमंत्री कृषक सम्मान निध्यन्तर्गतं कृषकाणां लघु व्ययपूर्तये आर्थिक साहाय्यमपि क्रियते। सरकार द्वारा कृषि सुधार के लिए कई कदम उठाया गया है। गांव में कृषि आधारित उद्योगों का विस्तार किया जा रहा है। किसान उत्पादन संघ, FPO और पैक्स जैसे सहकारी संगठनों का प्रसार किया जा रहा है। सरकार ने सहकारिता क्षेत्र में दुनिया की सबसे बड़ी भंडारण योजना पर काम शुरू कर लिया है। अंतर्राष्ट्रीय बाजार में मांग को ध्यान में रखते हुए सरकार प्राकृतिक खेती और इससे जुड़े उत्पादों की सप्लाई चेन को सशक्त कर रहे हैं। पीएम किसान सम्मान निधि के तहत किसानों को अपने छोटे खर्च पूरी करने के लिए वित्तीय सहायता प्रदान की जा रही है। पीएम किसान समुदाय केंद्रों के माध्यम से किसानों की विभिन्न जरूरतों को एक ही जगह पूरा किया जा रहा है।
राष्ट्रपतिपदासीना द्रौपदी मुर्मुः आतिशी इत्येतां दिल्ल्याः मुख्यमन्त्रित्वेन नियुक्तवती। आतिशी इत्येषा अद्य दिल्ल्याः मुख्यमन्त्रिपदाय शपथवचनं स्वीकुर्यात्। इतः पूर्वं राष्ट्रपतिना अरविन्द केजरीवालस्य दिल्ल्याः मुख्यमन्त्रिपदात् त्यागपत्रं स्वीकृतम्। एतन्मध्ये राष्ट्रपतिना आतिशीम् अतिरिच्य 5 अन्येषां मन्त्रिणां नियुक्त्यर्थमपि स्वीकृतिः प्रदत्ता। केन्द्रीय गृहमन्त्री अमितशाहः अद्य जम्मूकश्मीरे निर्वाचनजनसभां सम्बोधयेत्। तत्र अमितशाहः जम्मूसम्भागस्य मेण्ढर, सुरनकोट, रजौरी, थानामण्डी, अखनूर इत्येतेषु 5 विधानसभाक्षेत्रेषु निर्वाचनसभाः सम्बोधयिष्यति। एतदर्थं गृहमन्त्री गतदिने एव जम्मूकश्मीरं प्राप्तवान्। विदेशवार्तायां श्रीलङ्कादेशे अद्य राष्ट्रपतिपदनिर्वाचनाय मतदानानि अनुष्ठास्यन्ते। एतस्मिन् निर्वाचने भारतं समेत्य जगतः दृष्टिः अस्ति। द्विवर्षपूर्वम् आर्थिकसङ्कटकारणेन प्रायः दुःस्थितिं प्राप्ते एतस्मिन् द्वीपराष्ट्रे 38 प्रत्याशिनः राष्ट्रपतिपदनिर्वाचनाय स्पर्धन्ते। मुख्यस्पर्धा तावत् प्रवर्तमान राष्ट्रपतेः रानिल विक्रमसिंघे इत्येतस्य नेशनल पीपल्स पावर गठबन्धन इति संयुत्याः प्रत्याशिनः अनुरा कुमार दिसानायके इत्येतस्य अथ एसजेबी नेतुः साजिद प्रेमदासा इत्येतस्य मध्ये अस्ति। ध्येयं यत् तत्र 70 लक्षाधिकैककोटि मतदातारः नैजं मताधिकारं प्रयोक्ष्यन्ति। भारतीयान्तरिक्षानुसन्धानसङ्घटन प्रमुखः एस सोमनाथः भारतस्य अन्तरिक्षाभियानेषु चन्द्रयान-4, गगनयान इत्येताभ्यां विषये नूतनां सूचनां दत्तवान्। तेन उक्तं यत् प्राविधिकपक्षेषु कार्यं सम्पन्नम् अभवत्। चन्द्रयान-4 चन्द्रमसं गत्वा तत्र अवतरणं करिष्यति। अभियानं सम्पाद्य पुनः पृथिव्यां प्रत्यावर्तयिष्यति। पृथिव्यां पुनरागमनं सर्वथा भिन्नम् अभियानम् अस्ति। No, we just announced. No, cabinet just announced its approval. So updates will happen in the next few months. Right now, we have completed the engineering. We got the approval from cabinet. It has to go through many layers of approval now. Financial approval has to happen. Then we'll start by working on the detail engineering. See, Chandrayaan-3 was only to go there and land softly. So now to come back from moon back here, it is equivalent to another one more mission. So the overall size of the satellite becomes almost double. The number of modules become 5. And we don't have launch capability, so we have to do with the 2 launches. Then the sample has to come back like a re-entry type of capsule. We'll have to bring it back. So Chandrayaan-4 is now here in this shape. In the model only, it will be engineered in the coming days. Gaganyaan is ready for launch. We are trying for this year end for the first unmanned mission. चेन्नई निकष स्पर्धायां भारतस्य बांग्लादेशं विरुध्य सुदृढा स्थितिः अस्ति। भारतीयं दलं साम्प्रतं यावत् 8,100 धावनाङ्कैः अग्रत्वं भजमानमस्ति। तावत् स्पर्धायाः द्वितीयक्रमे भारतेन क्रीडकत्रयस्य हानिपुरस्सरं साम्प्रतं यावत् 81 धावनाङ्काः अर्जिताः सन्ति। एतद्वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।